आख्याह्वे अभिधानञ्च आख्याह्वे अभिधानञ्च आख्याह्वे अभिधानञ्च आख्याह्वे अभिधानञ्च नामधेयञ्च नाम च नामधेयञ्च नाम च आख्याह्वे अभिधानञ्च नामधेयञ्च नाम च आख्याह्वे अभिधानञ्च नामधेयञ्च नाम च हूतिकारणह्वानं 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 संहूतिर्बहुभिः कृता संहूतिर्बहुभिः कृता संहूतिर्बहुभिः कृता संहूतिर्बहुभिः कृता हूतिकारणह्वानं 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 संहूतिर्बहुभिः कृता हूतिकारणह्वानं संहूतिर्बहुभिः कृता हूतिकारणह्वानं संहूतिर्बहुभिः कृता हूतिकारणह्वानं संहूतिर्बहुभिः कृता विवादो व्यवहारः स्यात् विवादो व्यवहारस्य विवादो व्यवहारः स्यात् विवादो व्यवहारस्य दुपन्यासस्तु वाङ्मुखम् उपन्यासस्तु वाङ्मुखम् दुपन्यासस्तु वाङ्मुखम् उपन्यासस्तु वाङ्मुखम् विवादो व्यवहारः स्यादुपन्यासस्तु वाङ्मुखम् विवादो व्यवहारस्य उपन्यासस्तु वाङ्मुखम् उपोद्धात उदाहारः उपोद्धात उदाहारः उपोद्धात उदाहारः उपोद्धात उदाहारः सपनं सपथः पुमान् सपनं सपदः पुमान् प्रश्न उपोद्धात उदाहारः सपनं सपथः पुमान् उपोद्धात उदाहारः सपनं सपदः पुमान् प्रश्नोनुयोगः पृच्छा च प्रश्नो नियोगः पृच्छा च प्रश्नोनुयोगः पृच्छा च प्रश्नो नियोगः पृच्छा च प्रतिवाक्योत्तरे समे प्रतिवाक्योत्तरे समे प्रतिवाक्योत्तरे समे प्रतिवाक्योत्तरे समे प्रश्नोनुयोगः पृच्छा च प्रतिवाक्योत्तरे समे प्रश्नो नियोगः पृच्छा च प्रतिवाक्योत्तरे समे मिथ्याभियोगोऽभ्याख्यान मिथ्याभियोगो व्याख्यान मिथ्याभियोगोऽभ्याख्यान मिथ्याभियोगो व्याख्यान मथ मिथ्याभिशंसनम् मत मिथ्याभिशंसनम् मथ मिथ्याभिशंसनम् मत मिथ्याभिशंसनम् मिथ्याभियोगोऽभ्याख्यान मथ मिथ्याभिशंसनम् मिथ्याभियोगो व्याख्यान मत मिथ्याभिशंसनम् अभिशापः प्रणादस्तु अभिशापः प्रणादस्तु अभिशापः प्रणादस्तु अभिशापः प्रणादस्तु शब्दः स्यादनुरागजः शब्दः स्यादनुरागजः अभिशापः प्रणादस्तु शब्दः स्यादनुरागजः अभिशापः प्रणादस्तु शब्दः स्यादनुरागजः यशः कीर्तिः समज्ञा च यशः कीर्तिः समज्ञा च यशः कीर्तिः समज्ञा च यशः कीर्तिः समज्ञा च स्तवः स्तोत्रं स्तुतिर्नुतिः स्तवः स्तोत्रं स्तुतिर्नुतिः स्तवः स्तोत्रं स्तुतिर्नुतिः स्तवः स्तोत्रं स्तुतिर्नुतिः यशः कीर्तिः समज्ञा च स्तवः स्तोत्रं स्तुतिर्नतिः यशः कीर्तिः समज्ञा च स्तवः स्तोत्रं स्तुतिर्नुतिः यशः कीर्तिः समज्ञा च स्तवः स्तोत्रं स्तुतिर्नुतिः यशः कीर्तिः समज्ञा च स्तवः स्तोत्रं स्तुतिर्नुतिः आम्रेरितं द्विस्त्रिरुक्त आम्रेडितं दुस्त्रिरुक्त आम्रेरितं द्विस्त्रिरुक्त आम्रेडितं दुस्त्रिरुक्त मुच्चैर्घुष्टं तु घोषणा मुच्चैर्घुष्टं तु घोषणा आम्रेरितं द्विस्त्रिरुक्त मुच्चैर्घुष्टं तु घोषणा आम्रेडितं दुस्त्रिरुक्त मुच्चैर्घुष्टं तु घोषणा आम्रेरितं द्विस्त्रिरुक्त मुच्चैर्घुष्टं तु घोषणा आम्रेडितं दुस्त्रिरुक्त मुच्चैर्घुष्टं तु घोषणा काकुः स्त्रियाम्बिकारो यः काकुः स्त्रियाम्बिकारो यः काकुः स्त्रियाम्बिकारो यः काकुः स्त्रियाम्बिकारो यः शोकभीत्यादिभिर्ध्वनेः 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 काकुः स्त्रियाम्बिकारो यः शोकभीत्यादिभिर्ध्वनेः काकुः स्त्रियाम्बिकारो यः शोकभीत्यादिभिर्ध्वनेः
अवर्णाक्षेप निर्वाद अवर्णाक्षेप निर्वाद अवर्णाक्षेप निर्वाद अवर्णाक्षेप निर्वाद परिवादापवादवत् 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 अवर्णाक्षेप निर्वाद परिवादापवादवत् अवर्णाक्षेप निर्वाद परिवादापवादवत् उपक्रोशो जुगुप्सा च उपक्रोशो जुगुप्सा च उपक्रोशो जुगुप्सा च उपक्रोशो जुगुप्सा च कुत्सा निंदा च गर्हणे कुत्सा निंदा च गर्हणे कुत्सा निंदा च गर्हणे कुत्सा निंदा च गर्हणे उपक्रोशो जुगुप्सा च कुत्सा निंदा च गर्हणे उपक्रोशो जुगुप्सा च कुत्सा निंदा च गर्हणे पारुष्यमतिवादः स्यात् पारुष्यमतिवादः स्यात् पारुष्यमतिवादः स्यात् पारुष्यमतिवादः स्यात् भर्त्सनं त्वपकारगीः भर्त्सनं त्वपकारगी स्यात् बोलना है यहाँ स्यात् भर्त्सनं है पारुष्यमतिवादः स्यात् भर्त्सनं त्वपकारगीः पारुष्यमतिवादः स्यात् भर्त्सनं त्वपकारगी यः सनिन्द उपालम्भस् यः सनिन्द उपालम्भस् यः सनिन्द उपालम्भस् यः सनिन्द उपालम्भस् तत्र स्यात् परिभाषणम् तत्र स्यात् परिभाषणम् तत्र स्यात् परिभाषणम् तत्र स्यात् परिभाषणम् यः सनिन्द उपालम्भस् तत्र स्यात् परिभाषणम् यः सनिन्द उपालम्भस् तत्र स्यात् परिभाषणम् तत्र त्वाक्षारणायः स्यात् तत्र त्वाक्षारणाय स्यात् तत्र त्वाक्षारणायः स्यात् तत्र त्वाक्षारणाय स्यात् दाक्रोशो मैथुनं प्रति दाक्रोशो मैथुनं प्रति दाक्रोशो मैथुनं प्रति दाक्रोशो मैथुनं प्रति तत्र त्वाक्षारणायः स्यात् दाक्रोशो मैथुनं प्रति तत्र त्वाक्षारणाय स्यात् दाक्रोशो मैथुनं प्रति स्यादाभाषणमालापः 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 प्रलापोऽनर्थकं वचः प्रलापोऽनर्थकं वचः प्रलापोऽनर्थकं वचः प्रलापोऽनर्थकं वचः अनुलापो मुहुर्भाषा अनुलापो मुहुर्भाषा अनुलापो मुहुर्भाषा अनुलापो मुहुर्भाषा विलापः परिदेवनं विलापः परिदेवनं विलापः परिदेवनं विलापः परिदेवनम् अनुलापो मुहुर्भाषा विलापः परिदेवनम् अनुलापो मुहुर्भाषा विलापः परिदेवनम् विप्रलापो विरोधोक्तिः विप्रलापो विरोधोक्तिः विप्रलापो विरोधोक्तिः विप्रलापो विरोधोक्तिः संलापो भाषणं मिथः संलापो भाषणं मिथः संलापो भाषणं मिथः संलापो भाषणं मिथः विप्रलापो विरोधोक्तिः संलापो भाषणं मिथः विप्रलापो विरोधोक्तिः संलापो भाषणं मिथः सुप्रलापः सुवचन सुप्रलापः सुवचन सुप्रलापः सुवचन सुप्रलापः सुवचन मपलापस्तु निह्नवः मपलापस्तु निह्नवः मपलापस्तु निह्नवः मपलापस्तु निह्नवः सुप्रलापः सुवचन मपलापस्तु निह्नवः सुप्रलापः सुवचन मपलापस्तु निह्नवः सुप्रलापः सुवचन मपलापस्तु निह्नवः सुप्रलापः सुवचन मपलापस्तु निह्नवः मपलापस्तु निह्नवः मपलापस्तु निह्नवः सुप्रलापः सुवचन मपलापस्तु निह्नवः सुप्रलापः सुवचन मपलापस्तु निह्नवः चोद्यमाक्षेपाभियोगौ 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 सापाक्रोशौ दुरेषणा सापाक्रोशौ दुरेषणा सापाक्रोशौ दुरेषणा सापाक्रोशौ दुरेषणा चोद्यमाक्षेपाभियोगौ सापाक्रोशौ दुरेषणा चोद्यमाक्षेपाभियोगौ सापाक्रोशौ दुरेषणा अस्त्रीचाटुचटुश्लाघा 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 प्रेम्णा मिथ्याविकथनम् प्रेम्णा मिथ्याविकथनम् प्रेम्णा मिथ्याविकथनम् प्रेम्णा मिथ्याविकथनम् सन्देशवाग्वाचिकं स्यात् सन्देशवाग्वाचिकं स्यात् सन्देशवाग्वाचिकं स्यात् सन्देशवाग्वाचिकं स्यात् वाग्भेदास्तु त्रिसूत्तरे वाग्भेदास्तु त्रिसूत्तरे वाग्भेदास्तु त्रिसूत्तरे वाग्भेदास्तु त्रिसूत्तरे सन्देशवाग्वाचिकं स्यात् वाग्भेदास्तु त्रिसूत्तरे सन्देशवाग्वाचिकं स्यात् वाग्भेदास्तु त्रिसूत्तरे रुसती वाग्कल्याणी रुसती वाग्कल्याणी रुसती वाग्कल्याणी रुसती वाग्कल्याणी
स्यात्कल्या तु शुभात्मिका स्यात्कल्या तु शुभात्मिका स्यात्कल्या तु शुभात्मिका स्यात्कल्या तु शुभात्मिका रुसती वाग्कल्याणी स्यात्कल्या तु शुभात्मिका रुसती वाग्कल्याणी स्यात्कल्या तु शुभात्मिका अत्यर्थमधुरं सान्त्वम् अत्यर्थमधुरं सान्त्वम् अत्यर्थमधुरं सान्त्वम् अत्यर्थमधुरं सान्त्वम् संगतं हृदयंगमम् संगतं हृदयंगमम् संगतं हृदयंगमम् संगतं हृदयंगमम् अत्यर्थमधुरं सान्त्वं संगतं हृदयंगमम् अत्यर्थमधुरं सान्त्वं संगतं हृदयंगमम् निष्ठुरं परुषं ग्राम्य निष्ठुरं परुषं ग्राम्य निष्ठुरं परुषं ग्राम्य निष्ठुरं परुषं ग्राम्य मश्लीलं सुनृतं प्रिये मश्लीलं सुनृतं प्रिये मश्लीलं सुनृतं प्रिये मश्लीलं सुनृतं प्रिये निष्ठुरं परुषं ग्राम्य मश्लीलं सुनृतं प्रिये निष्ठुरं परुषं ग्राम्य मश्लीलं सुनृतं प्रिये मश्लीलं सुनृतं प्रिये मश्लीलं सुनृतं प्रिये निष्ठुरं परुषं ग्राम्य मश्लीलं सुनृतं प्रिये निष्ठुरं परुषं ग्राम्य मश्लीलं सुनृतं प्रिये सन्तेथ संकुलक्लिष्टे सन्तेत संकुलक्लिष्टे सत्तेथ संकुलक्लिष्टे सत्तेत संकुलक्लिष्टे सत्तेथ संकुलक्लिष्टे सत्तेत संकुलक्लिष्टे सत्तेथ संकुलक्लिष्टे सत्तेत संकुलक्लिष्टे परस्पर पराहते परस्पर पराहते परस्पर पराहते परस्पर पराहते सत्तेथ संकुलक्लिष्टे परस्पर पराहते सत्तेत संकुलक्लिष्टे परस्पर पराहते लुप्तवर्णपदं ग्रस्तं लुप्तवर्णपदं ग्रस्तं निरस्तं त्वरितोदितं निरस्तं त्वरितोदितं निरस्तं त्वरितोदितं निरस्तं त्वरितोदितं लुप्तवर्णपदं ग्रस्तं निरस्तं त्वरितोदितं लुप्तवर्णपदं ग्रस्तं निरस्तं त्वरितोदितम् अम्बूकृतं सनिष्ठीव अम्बूकृतं सनिष्ठीव अम्बूकृतं सनिष्ठीव अम्बूकृतं सनिष्ठीव मबद्धं स्यादनर्थकम् मबद्धं स्यादनर्थकम् मबद्धं स्यादनर्थकम् मबद्धं स्यादनर्थकम् अम्बूकृतं सनिष्ठीव मबद्धं स्यादनर्थकम् अम्बूकृतं सनिष्ठीव मबद्धं स्यादनर्थकम् अनक्षरमवाच्यं स्या अनक्षरमवाच्यं स्या अनक्षरमवाच्यं स्या अनक्षरमवाच्यं स्या दाहतं तुम्रसार्थकम् दाहतं तुमृसार्थकम् दाहतं तुम्रसार्थकम् दाहतं तुमृसार्थकम् सो अनक्षरमवाच्यं स्या दाहतं तुम्रसार्थकम् अनक्षरमवाच्यं स्या दाहतं तुमृसार्थकम् सोल्लुण्ठनं तु सोत्प्रासम् सोल्लुण्ठनं तु सोत्प्रासम् सोल्लुण्ठनं तु सोत्प्रासम् सोल्लुण्ठनं तु सोत्प्रासम् भणितं रतिकूजितं भणितं रतिकूजितं भणितं रतिकूजितं भणितं रतिकूजितं सोल्लुण्ठनं तु सोत्प्रासं भणितं रतिकूजितं सोल्लुण्ठनं तु सोत्प्रासं भणितं रतिकूजितं श्राव्यं हृद्यं मनोहारि श्राव्यं हृद्यं मनोहारि श्राव्यं हृद्यं मनोहारि श्राव्यं हृद्यं मनोहारि विस्पष्टं प्रकटोदितं विस्पष्टं प्रकटोदितं विस्पष्टं प्रकटोदितं विस्पष्टं प्रकटोदितं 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 है भैया, इसको ध्यान रखना। अथ म्लिष्टमविस्पष्टम् अथ म्लिष्टमविस्पष्टम् अथ म्लिष्टमविस्पष्टम् अथ म्लिष्टमविस्पष्टम् वितथं त्वनृतं वचः वितथं त्वनृतं वचः अथ म्लिष्टमविस्पष्टम् वितथं त्वनृतं वचः अथ म्लिष्टमविस्पष्टं वितथं त्वनृतं वचः सत्यं तथ्यमृतं सम्यक्
सत्यं तथ्यमृतं सम्य सत्यं तथ्यमृतं सम्य सत्यं तथ्यमृतं सम्य गमूनि त्रिषु तद्वति गमूनि त्रिषु तद्वति गमूनि त्रिषु तद्वति गमूनि त्रिषु तद्वति शब्दे निनाद निनद ध्वनिध्वानरवस्वनाः शब्दे निनाद निनद ध्वनिध्वानरवस्वनाः स्वान निर्घोष निर्ह्राद स्वान निर्घोष निर्ह्राद स्वान निर्घोष निर्ह्राद स्वान निर्घोष निर्ह्राद नाद निस्वान निस्वनाः नाद निस्वान निस्वनाः नाद निस्वान निस्वनाः नाद निस्वान निस्वनाः स्वान निर्घोष निर्ह्राद नाद निस्वान निस्वनाः स्वान निर्घोष निर्ह्राद नाद निस्वान निस्वनाः आरवारावसन्रावा आरवारावसन्रावा विरावा अथ मर्मरः विरावा अथ मर्मरः आरवारावसन्रावा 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 विरावा अथ मर्मरः विरावा अथ मर्मरः वसन्रावा विरावा अथ मर्मरः आरवारावसन्रावा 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 विरावा अथ मर्मरः स्वनिते वस्त्रपर्णानां स्वरिते वस्त्रपर्णानां भूषणानां तु सिञ्जितं भूषणानां तु सिञ्जितं स्वनिते वस्त्रपर्णानां स्वनिते वस्त्रपर्णानां भूषणानां तु सिञ्जितं भूषणानां तु सिञ्जितं स्वनिते वस्त्रपर्णानां भूषणानां तु सिञ्जितं स्वनिते वस्त्रपर्णानां भूषणानां तु सिञ्जितं निक्वाणो निक्वणः क्वाणः निक्वाणो निक्वणः क्वाणः निक्वाणो निक्वणः क्वाणः निक्वाणो निक्वणः क्वाणः क्वणः क्वणनमित्यपि क्वणः क्वणनमित्यपि क्वणः क्वणनमित्यपि क्वणः क्वणनमित्यपि निक्वाणो निक्वणः क्वाणः क्वणः क्वणनमित्यपि निक्वाणो निक्वणः क्वाणः क्वणः क्वणनमित्यपि वीणायाः क्वणिते प्रादेः वीणायाः क्वणिते प्रादेः वीणायाः क्वणिते प्रादेः वीणायाः क्वणिते प्रादेः प्रक्वाणप्रक्वणादयः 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 वीणायाः क्वणिते प्रादेः वीणायाः क्वणिते प्रादेः प्रक्वाणप्रक्वणादयः प्रक्वाणप्रक्वणादयः वीणायाः क्वणिते प्रादेः प्रक्वाणप्रक्वणादयः वीणायाः क्वणिते प्रादेः प्रक्वाणप्रक्वणादयः कोलाहलः कलकलस् कोलाहलः कलकलस् कोलाहलः कलकलस् कोलाहलः कलकलस् तिरश्चां वासितं ऋतं तिरश्चां वासितं ऋतं तिरश्चां वासितं ऋतं तिरश्चां वासितं ऋतं स्त्री प्रतिश्रुत प्रतिध्वाने स्त्री प्रतिसुत प्रतिध्वाने स्त्री प्रतिश्रुत प्रतिध्वाने स्त्री प्रतिसुत प्रतिध्वाने गीतं गानमिमे समे गीतं गानमिमे समे गीतं गानमिमे समे गीतं गानमिमे समे स्त्री प्रतिश्रुत प्रतिध्वाने गीतं गानमिमे समे स्त्री प्रतिसुत प्रतिध्वाने गीतं गानमिमे समे इति शब्दादिवर्गः इति शब्दादिवर्गः अथ नाट्यवर्गः अथ नाट्यवर्गः अथ नाट्यवर्गः अथ नाट्यवर्गः निषादरसभगान्धार निषादर्शभगान्धार निषादरसभगान्धार निषादर्शभगान्धार षड्जमध्यमधैवताः सर्जमध्यमदैवताः षड्जमध्यमधैवताः सर्जमध्यमदैवताः
पंचमश्चेत्यमी सप्त पंचमश्चेत्यमी सप्त पंचमश्चेत्यमी सप्त पंचमश्चेत्यमी सप्त तंत्रीकंठोत्थिताः स्वराः तंत्रे कंठोस्थिताः स्वराः तंत्रीकंठोत्थिताः स्वराः तंत्री कंठोस्थिताः स्वराः पंचमश्चेत्यमी सप्त तंत्रीकंठोत्थिताः स्वराः पंचमश्चेत्यमी सप्त तंत्री कंठोस्थिताः स्वराः पंचमश्चेत्यमी सप्त तंत्रीकंठोत्थिताः स्वराः पंचमश्चेत्यमी सप्त तंत्री कंठोस्थिताः स्वराः काकलीतुकले सूक्ष्मे काकलीतुकले सूक्ष्मे काकलीतुकले सूक्ष्मे काकलीतुकले सूक्ष्मे ध्वनौ तु मधुरास्फुटे ध्वनौ तु मधुरास्फुटे ध्वनौ तु मधुरास्फुटे ध्वनौ तु मधुरास्फुटे काकलीतुकले सूक्ष्मे ध्वनौ तु मधुरास्फुटे काकलीतुकले सूक्ष्मे ध्वनौ तु मधुरास्फुटे कलौ मन्द्रस्तु गम्भीरे कलो मन्द्रस्तु गम्भीरे कलौ मन्द्रस्तु गम्भीरे कलो मन्द्रस्तु गम्भीरे तारोत्युच्चैस्त्रयस्त्रिषु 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 कलो मन्द्रस्तु गम्भीरे तारोत्युच्चैस्त्रयस्त्रिषु कलो मन्द्रस्तु गम्भीरे तारोत्युच्चैस्त्रयस्त्रिषु